व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य तृतीयाध्यायस्य चतुर्थपादस्य व्याख्यानं प्रचलति। अद्य पूर्वम् उपसंवादाशंकयोश्च इति सूत्रस्य व्याख्यानं भवति। तत्रादौ यथा जानन्ति पूर्वं काशिका दृष्ट्या सूत्रस्य तात्पर्यम् उच्यते अस्माभिः, अनन्तरं महाभाष्य दृष्ट्या तस्य सूत्रस्य विचारः भवति। अद्य उपसंवादाशंकयोश्च इति सूत्रस्य अर्थं व्याख्यानं वा विदधन् काशिकाकारः वदति उपसंवादः परिभाषणम्। उपसंवाद शब्दस्य परिभाषणम् इत्यर्थः भवति। तो तत्र उपसंवादः एवं रूपेण कर्तव्ये पणबन्धः, उपसंवादनं कर्तव्ये पणबन्धः। यदि मे भवान् इदं कुर्यात् अहमपि भवते इदं दास्यामि, एवं रूपेण तत्र कर्तव्ये पणबन्धः भवति। कारणतः कार्यानुसरणं तर्कः उत्प्रेक्षा आशंका। कारणतः कार्यानुसरणं तर्कः अर्थात उत्प्रेक्षा सा एव आशंका इति कथ्यते। एवं एतस्मिन् विषये ज्ञातव्यं वर्तते। यदि काशिकाकारः समेषामपि शब्दानां सम्यक्तया अर्थप्रदर्शनं कुरुते, अतएव अत्र उपसंवाद इति विषये उपसंवादः परिभाषणं, तत्र तादृशं परिभाषणं कर्तव्यपणबन्धरूपः भवति इति कृत्वा यदि मे भवान् इदं कुर्यात् अहमपि भवते इदं दास्यामि, एवं रूपेण पणबन्धः भवति। आशंका विषयेपि कारणतः कार्यानुसरणम् अर्थात् कारणानुसारेण कार्यस्य अनुसरणं, तस्य कार्यस्य सम्पादनं वा तत्र तेन रूपेण यः कश्चन तर्कः भवति सः तर्कः एव उत्प्रेक्षा कथ्यते। सा उत्प्रेक्षा एव आशंकापदेनापि उच्यते। एवं उपसंवादे आशंकायां च गम्यमानायां छन्दसि विषये धातोर्लेट् लकारः भवति, लेट् प्रत्ययः भवति। अर्थात लेट् प्रत्ययस्य विधान विषये तत्र एवं ज्ञातव्यं भवति यत् लिङ्गर्थे लेट् प्रत्ययः भवति, एवमेव उपसंवाद विषये आशंका विषये चापि तत्र लेट् लकारस्य विधानं भवति धातोः। लिङ्गर्थे लेट् सूत्रस्य व्याख्यानं तावत् पूर्वं विद्यते, किन्तु लिङ्गर्थे लेट् सूत्रस्य व्याख्यानं भाष्ये नास्ति इति कृत्वा उपसंवादशंकयोश्च इत्यस्य व्याख्यानम् अत्र भवति। तत्र एवं उपसंवादे अर्थात् कर्तव्यपणिबन्ध विषये यत् परिभाषणम्, आशंकायाम् अर्थात् कारणतः कार्यानुसरण रूप उत्प्रेक्षा अर्थात् आशंकायां गम्यमानायां छन्दसि विषये लेट् प्रत्ययः भवति, लेट् लकारस्य विधानं भवति। उपसंवाद विषये यथा तत्र एक प्रयोगः वर्तते, अहमेव पशूनामीशै इति एवं प्रयोगः वर्तते। मदमा एव वो गृहागृह्यान्तै, अत्र पशूनामीशै इति
लेट् लकारस्य रूपं वर्तते एवं गृह्यान्ते इत्यपि लेट् लकारस्य रूपं वर्तते। मद्देवत्यान्येव वः पात्राणि उच्यांतै, अत्रापि तथैव वर्तते। अत्र उच्यांत्यै इति प्रयोगः लेट् लकारस्य भवति। आशंकायां च नेजिह्वायन्तो नरकं पताम इति प्रयोगः वर्तते। अत्र पताम इति लेट् लकारस्य प्रयोगः वर्तते। नेजिह्वायन्तो नरकं पताम, जिह्वाचरणे नरकं पातः आशंक्यते। जिह्वाचरण कुटिलाचरण पापाचरण इत्यर्थः। तो ने जिह्वायन्तो नरकं पताम अर्थात जिह्वाचरणेन नरकपातः आशंक्यते। एवमेव तिङ्गर्थ एव अयम्, अयं तत्र तिङ्गर्थः एव भवति। नित्यार्थं तु वचनम्, अत्र एतद् वचनं यद् वर्तते तत् नित्यविधानार्थं वर्तते। पूर्वसूत्रे अन्यतरस्याम् इति विद्यते। पूर्वसूत्रेणां लिङ्गर्थे लेट् इति सूत्रम्। अत्र अन्यतरस्याम् इत्यस्य अनुवृत्तिर्भवति। अतएव अत्र यतोहि अत्र इतः पूर्वं सूत्रं वर्तते समुच्चयन्यतरस्याम्। समुच्चयन्यतरस्याम् इति सूत्रात् मण्डूकप्लुतिन्यायेन क्षम्यताम्, तत्र सामान्येनैव अन्यतरस्याम् इति सूत्रस्य, यतोहि निरर्थे लेट् छन्दसि अन्यतरस्याम् इत्यनयोरपि अनुवृत्तिर्भवति इति कृत्वा लिङ्गर्थे लेट् इति सूत्रं विकल्पेन तत्र लेट् लकारस्य विधानं करोति। अतः लिङ्गर्थे लेट् अपि भवति लोट् अपि भवति। छन्दसि विषये कार्यद्वयं तत्र निष्पद्यते। किन्तु एतत् सूत्रं नित्यं प्रवर्तते। अतएव अत्र पूर्व लिङ्गर्थे एव अयं लिङ्गर्थ एव अयं नित्यार्थं तु वचनं पूर्वसूत्रे अन्यतरस्याम् इति वर्तते। एवं काशिका ग्रन्थे एतस्य सूत्रस्य व्याख्यानं संजायते। भाष्यकारः एतस्मिन् सूत्रे कीदृशं विचारं प्रस्तौति तावत् वयं विचारयामः। पूर्वं तत्र एकं वार्तिकं वर्तते। उपसंवादाशंकयोर्वचनानर्थक्यं लिङ्गर्थत्वात्। यतो उपसंवादः अयमपि लिङ्गर्थः, आशंका अयमपि लिङ्गर्थः। यतोहि विधिनिमन्त्रणाधीश संप्रश्न प्रार्थनेषु लिङ्, तो विधिनिमन्त्रणाधीश संप्रश्न प्रार्थनेषु इत्यत्र उपसंवादः संभावना इत्यत्र संभावना एवं रूपेण एतद् वक्तुं शक्यते। आशंका अपि तेन रूपेण। तो लिङ्गर्थत्वात् तत्र एतस्य सूत्रस्य वैयर्थं वर्तते। एतस्य सूत्रस्य आवश्यकता नास्ति। लिङ्गर्थे लेट् इत्यनेव लेट् लकारः अत्रापि स्यात् लिङ्गर्थत्वात्। किमर्थम् उपसंवादाशंकयोश्च इति सूत्रम् इति प्रश्नः। उपसंवादाशंकयोर्वचनम् अनर्थकं किं कारणं लिङ्गर्थत्वात्। लिङ्गर्थे लेट् इत्येव सिद्ध्यं। कः पुनः लिङ्गर्थः? केचित् तावदाहुर् हेतुमतोर्लिङ् इति। हेतुमतोर्लिङ् इति सूत्रं वर्तते, सोऽपि लिङ्गर्थः। अपराहु वक्तव्य एव एतस्मिन् विशेषे लिङ् इत्यपि उक्तम्। अर्थात् एतस्मिन् अर्थेपि लिङ् लकारः वक्तव्यः। प्रयुज्यते हि लोके यदि मे भवान् इदं कुर्यात् अहमपि तो इदं दद्याम्। एवं रूपेण तत्र लिङ् लकारस्य प्रयोगः भवति पणबन्धविषये अपि उपसंवादविषये अपि। अतः अनेनैव सिद्ध्यति किमर्थम् एतत् सूत्रम् एवं रूपेण एतत् सूत्रस्य प्रत्याख्यानं भगवता भाष्यकारेण विहितं भवति अनेन तत्र। यतोहि एतस्य उत्तरं किमपि न दत्तं वर्तते। एतस्मिन् विषये कैयटस्य अथ च भाष्य तत्र नागेशभट्टस्यापि कश्चन विचारः वर्तते। सो विचारः अस्माभिः ज्ञातव्यः वर्तते इति कृत्वा पूर्वं तत्र प्रदीपग्रन्थम् अनन्तरम् उद्योतग्रन्थं वयं विचारयामः। तत्र प्रदीपकारः नित्यार्थम् इति चेत् छन्दस्य नित्यः अत्र लेट् दृश्यते इति प्रमाणभावः। नित्यार्थम् इति चेत् अर्थात् एतस्य उत्तरम् इत्थं दीयते यत् उपसंवादाशंकयोर्वचनानर्थक्यं नास्ति,
यतो हि तत्र तस्य विधानं विकल्पेन भवति उपसंवादाशंकयोश्च इति लिङ्गार्थे लिट् इति सूत्रस्य अथ च उपसंवादाशंकयोश्च इति नित्यं भवति इति कृत्वा नित्यार्थम् इदं वचनं वर्तते। एवं रूपेण एतस्य तादृशं व्याख्यानं वर्तते। अतः लेट् दृश्यते इत्यत्र प्रमाणभावः, अर्थात् वैकल्पिकः लेट् दृश्यते इत्यत्र कश्चन प्रमाणः न वर्तते। नित्यार्थमिति चेत् छन्दस् नित्यः अत्र लेट् दृश्यते इत्यत्र, नित्यः लेट् अत्र एतस्मिन् विषये दृश्यते इत्यत्र कश्चन प्रमाणः नास्ति। व्यवस्थित विभाषया वा नित्यं लेट् भविष्यति, अथवा अत्र अन्यतरस्याम् इत्यस्य ग्रहणं क्रियते तर्हि क्वचित् नित्यमपि भवति विभाषायाः व्यवस्थितत्वात् इष्टस्थले तत्र वैकल्पिकत्वम् एवं सर्वत्र वैकल्पिकं न भवति इत्यरूपेण अपि वक्तुं शक्यते। तेनापि नित्यता भवितुम् अर्हति। एवं रूपेण नित्यतायाः अपि खण्डनं विदधाति। हेतु मतोरिति उपसंवादः कर्तव्ये पणबन्धः यदि भवान् इदं कुर्याम् इदं ते दद्याम् एवं रूपेण पणबन्धः उपसंवादः भवति। तत्र करणं हेतुः दानं हेतुमत् एवं रूपेण तत्र हेतुभावः लिङ्गार्थः सिद्ध्यति। आशंकापि कारणात् कार्योत्प्रेक्षा इति हेतुभावः एव वर्तते। अतः उभयोऽपि हेतुभावात् अस्य लिङ्गार्थत्वम् अनयोः लिङ्गार्थत्वम् उपसंवादाशंकयोश्च सिद्ध्यति। फलतः अत्र लिङ्गार्थत्वादेव कर्तुं शक्यते, एतस्य आवश्यकता न वर्तते। एवं रूपेण कैयटः कथयति, अग्रे कथयति, कारणम् अवधिः दानम् अवधिमत् इति अवधिमद्भावः संवादः प्रतीयते न तु हेतुमेतद्भावः अपरे इत्यादि न कथयति। अपरे अपर आह वक्तव्य एव तस्मिन् विशेषे लिङ् इति अपर इत्यस्य कथयति। यतो अपरः कश्चन अन्यः अनेन वक्तुं शक्यते, कश्चन एवं भूतः अपि वर्तते अपरः यत् कथयति। एतत्सूत्रस्य आवश्यकता वर्तते भाष्ये एव वक्तव्य एव एतस्मिन् विशेषे लिङ् प्रयुज्यते हि लोके यदि मे भवान् इदं कुर्यात् अहमपि दद्याम्। अनेन किं भवति, तदैव एतस्य सम्बन्धः भवितुमर्हेत् यदा एतद् वचनं तत्र तावत् हेतुमद्भावलिङ्गार्थत्वेन गृहीतं न स्यात्। अत एव अत्र कैयटः कथयति, करणम् अवधिः, अत्र करणम् अवधिः, अवधिमत् दानम् अवधिमत्, करणम् अवधि, अत्र हेतुर्नास्ति अपितु अवधिः वर्तते, दानम् अपि अवधिमत् वर्तते। अतः अत्र हेतुभावः नास्ति, अवधिमद्भावः वर्तते। अतः अवधिमद्भावः उपसंवादः न तु हेतुमद्भावः। एवम् आशंकायामपि निश्चितः हेतुमद्भावः नास्ति इति भावः। तत्रापि लिट् प्रयोगसिद्धे अवश्यं वक्तव्यः लिङ् न तु सूत्र प्रत्याख्यानायैव। एवं रूपेण एतस्य कैयटः व्याख्यानं कृतवान्। अपर तत्र भाष्यकारस्य अपरे इति मत्वा अपर इत्याहु इत्यनेन यः यद् भाष्यकारः वदति तेनापि ज्ञायते अपर इत्यनेन, यतो हि उपसंवादशंकयोर्वचनम् अनार्थक्यं लिङ्गार्थत्वात् इति यत् कथनं वर्तते तत् वार्तिककारस्य वर्तते। भाष्यकारः अपरे आहु इत्यनेन मन्ये स्वकीयमतमपि प्रस्तौति, पूर्वाचार्याणामपि मतं तत्र प्रस्तौति इति वक्तुं शक्यते। अतः एतत् सूत्रस्य प्रत्याख्यानं न भवति इति अपर इति पदेन भाष्यकारः अपि तस्य प्रत्याख्यानाभावं समर्थयति सूत्रस्य। अथ च कैयटः अपि तस्य मतस्य पोषणं करोति। अत्र पश्यामस्तावत् उद्योतग्रन्थः एतस्मिन् विषये किं स्वीयं मतं प्रस्तौति। तदवस्तुदानस्य यद्यपि अत्र व्यवस्थिता इति वेदे आपाद्य रूपा अभावा सर्वविधन छन्दसि वैकल्पात् अदोषः इत्यन्ये वेदे आपाद्य रूपाभावात् सर्वविधीनां छन्दसि वैकल्पत्वादोषः इत्यनेन रूपेण वैकल्पिकत्वम् अपि वक्तुं शक्यते। अतः तत्र अन्यतरस्यामिति ग्रहस्यापि आवश्यकता नास्ति इति नागेशभट्टः अत्र व्यवस्थित विभाषा इति विषये तत्र स्वीयं मतं प्रस्तौति। करणं हेतुः इति विषये यत्र अत्र यथा हेतुमद्भावस्य इत्यसमर्थन विषये यत्र करणं हेतुः दानं हेतुमत् इति यद् उक्तं तस्मिन् विषये
कथयति तदुत्तरकालत्वात् दानस्य इति भावः अनेन तत्र हेतुत्वं तस्य व्याख्यातवान् करणम् अवधिः इति विषये तत्र स्वीयं सम्यक् मतं प्रस्तौति तद्वस्तुदानस्य तत्करणाभावेऽपि बहुशः दृष्टत्वात् तत्करणे सत्यपि बहुशः तद्दानाभावाच्च व्यक्तिविशेषयो सत्यपि पूर्वर्तित्वोत्तरवर्तित्वे नियमघटितकारणत्वस्य नैतत् शब्दतः भानं किन्तु अवधिमद्भावस्यैव इति भावः इति नागेशभट्टः अवधिमद्भावस्य सम्पूर्णं स्वरूपं प्रस्तौति। किमच्च तत् पुनः तत्र शृण्वन्तु तद्वस्तु दानस्य तत्करणाभावेऽपि यद्यपि तद्वस्तु दानं करणं भवेत् न वा भवेत् करणाभावेऽपि बहुशः दृष्टत्वात् तत्करणे किन्तु तत्करणत्वेन तस्य बहुधा तत्र दृश्यते। तो तत्करणत्वात् सत्यपि बहुशः दानाभावाच्च किन्तु बहुशः दानाभावोऽपि भवति। व्यक्तिविशेषयोः सत्यपि पूर्ववर्तित्वोत्तरवर्तित्वे नियमघटितकारणत्वस्य नैतत् शब्दतः भानं भवति किन्तु अवधिमद्भावस्यैव ज्ञानं भवति। एवं रूपेण अवधिमद्भावः अत्र स्वीक्रियते न तु हेतुमद्भावः। भाष्ये इदम् आशंकायाः अपि उदाहरणं स्वीकरणीयम्। संभावनापरत्वेन तद्व्याख्याने संभावनात् संभावनैव चाशंका आशंकायामपि इति कैयटः तत्र हेतुवद्भावः नास्ति इत्यरूपेण आशंकायाम् आशंकाभाव एवं रूपेण तत्र स्वीकृतवान्। तो अकरणादकार्योत्प्रेक्षः अपि दर्शनात् इति बोध्यम्। एवम् अत्र कैयटः अपि नागेशभट्टः अपि उभौ अपि एतस्य सूत्रस्य स्वीकारः आवश्यकः इत्येव एतौ समर्थयतः। एवं एतस्य सूत्रस्य प्रत्याख्यानं यद्यपि वार्तिककारेण विहितमासीत् किन्तु भाष्यकारः कैयटः नागेशभट्टश्च एते सर्वेपि एतस्य सूत्रस्य समर्थनं कुर्वन्ति। अतः एतस्य सूत्रस्य आवश्यकता अवधिमद्भावरूपे उपसंवादे आशंकायां च आवश्यकता अस्त्येव। अतः एतस्मिन् विषये अनेनैव लेट् लकारः विधातव्यः न तु लिङ्गर्थे लेट् इति सूत्रे इति सिद्ध्यति। अग्रे तावत् सूत्रं वर्तते तुमर्थे से न से असेन कसे कसेन अध्यय अध्ययन कध्यय कध्ययन श्रद्धे श्रद्धयन तवै तवै तवें तवेन इति सूत्रं वर्तते। एतस्य सूत्रस्य व्याख्यानं कीदृशं वर्तते एतस्मिन् विषये पूर्वं काशिकाग्रन्थं पश्यामः। यथा अत्र छन्दस् इत्येव यतो यत्रापि छन्दस् इत्यस्य अनुवृत्तिर्भवति। तुमर्थ इति शब्दस्य अर्थः तुमनः अर्थः तुमर्थः यस्मिन् अर्थे तुमुन् प्रत्ययः भवति। यथा कालसमये वेलासु तुमुन् इति सूत्रं वर्तते। अपरमपि सूत्रं वर्तते यत् तुमुन् प्रत्ययं कुर्यात्। तत्र छन्दसि विषये धातोः सेन प्रभृतयः प्रत्ययः भवन्ति तुमर्थे। तो तुमर्थः मुख्यः कः वर्तते? भावः। तुमर्थः भावः। प्रश्नः भवति कथं ज्ञायते तुमर्थः भावः भवति? उच्यते वचन सामर्थ्यात् वचन ग्रहण सामर्थ्यात् तथा कल्प्यते। तावद् अयं कर्तुः अपकृष्यते। अयं कर्तुः अपकृष्यते न चान्यस्मिन् अर्थे तुमुन् आदिश्यते। अत्र तावदयं कर्तुः अपकृष्यते। कर्तुः इत्यस्य अपकर्षणं भवति। न च अन्यस्मिन् अर्थे तुमुन् आदिश्यते। तुमुन् इत्यर्थस्य तुमर्थस्य तत्र आदेशनं भिन्न तत्र भावा भिन्नार्थे नास्ति। अतएव तस्यैव अत्र स्वरूपं वर्तते। अनिर्दिष्टार्थाश्च प्रत्ययः स्वार्थे भवन्ति। तो अनिर्दिष्टार्थः नाम
भिन्नः कश्चन अर्थः तुमुनः अति तत्र आदिष्टः स्यात् तस्मिन् अर्थे तुमुनः विधानं भवेत् यतो हि भावे इति सूत्रस्य अधिकारस्य सत्त्वात् तुमर्थः भावः भवति कश्चन भिन्नः अर्थः भावः नाम क्रिया व्यापारः तो अन्यदृष्टार्थाश्च प्रत्ययः स्वार्थे भवन्ति येषां प्रत्ययानां कश्चन विशिष्टः अर्थः निर्दिष्टः नास्ति तर्हि सः प्रत्ययः धातोः तत्र भाव स्वार्थे भवति स्वार्थः अत्र नाम भावः स्वार्थश्च धातूनां भावः एव से इत्यस्य उदाहरणं वर्तते वक्षे वच धातोः से इति प्रत्ययः चकारस्य कुत्वे तो वक इति भवति सकारस्य षत्वे कः समय क्षे कृते वक्षे इति रूपं जायते एवं सेन इत्यापि सतावा मेषे रथानाम् अत्र इण धातोः सेन प्रत्यय कृते एषे इति रूपं वर्तते असे असेन इत्यस्य कत्वे दक्षाय जीवसे जीवसे इति रूपं भवति असे असेन इति अत्र असे असेन से सेन इत्यनयोः विषये तत्र भेदः कः से प्रत्यय कृते से तथैव रूपं सेन इति प्रत्यय कृते से तथैव रूपं भेदः कः भवति से इति प्रत्यय कृते सति अत्र अन्तोदात्तः भवति सेन इति प्रत्यय सेन इत्यादि सूत्रेण आद्योदात्तः भवति सः प्रत्ययान्तः शब्दः एवमेव असे असे नित्यविबोधः अतएव लिखते स्वरे विशेष से इत्यत्र प्रेषे भगाय अत्र प्रपूर्वक इण तत्र इणगतौ धातुः वर्तते प्र इ एवं रूपेण तत्र क्षे इति प्रत्यय ककारस्य तत्र संज्ञायां जातं से इति भवति तत्र आद्गुणः इति गुणे प्रेषे इति रूपं भवति अन्यथा इषे इति रूपं स्यात् अत्र कित्वात् गुणाभावः भवति कसेन इत्यत्र श्रीयसे श्री धातु अत्र इयङ् आदेशे कृते श्रीयसे इति रूपम् अध्यय अध्ययन इत्यस्य कामम् उपाचरध्यै अत्र उपूर्वक आंग पूर्वक चर गतिभक्षणो धातोः अध्यय अध्ययन प्रत्यय कृते सति तत्र सुपाचरध्यै मुपा अध्ययन कामम् उपाचरध्यै इति रूपम् अत्रापि स्वरविशेषः एवं कध्यै प्रत्ययः आहुबध्यै इति तत्र वर्तते आहुवध्यै अत्र कध्यै इति प्रत्यय आंग पूर्वक हु दाना दनयोः इति धातुः तस्मात् कध्यै प्रत्ययः उमङ् इति आदेशे आहुवध्यै इति भवति एवं कध्ययन इत्यस्य श्रियध्यै इति रूपम् अत्र दत्तम् श्रद्धै श्रद्धेन इति वायौ पिबध्यै पाने धातोः अत्र श्रद्धै श्रद्धेन इति प्रत्यय पिबध्यै इति रूपं भवति यतो षित् वर्तते अतः पा इत्यस्थाने पिब इति पाघ्राद्मः इति सूत्रेण पिब इति आदेशः भवति तेन पिबध्यै इति रूपम् राधसः सह मादयध्यै अत्र मादयध्यै इति रूपं वर्तते तो मादयध्यै इति श्रद्धै श्रद्धेन इत्यस्यैव भवति एवं अग्रे तत्र तवै इति प्रत्ययस्य सोममिन्द्राय पातवै अत्र पारक्षणे धातोः तवै प्रत्ययस्य पातवै इति भवति तवेङ् इत्यस्य दशमे मासि सूतवे श्रोङ् प्राणि प्रसवे इति धातुः अत्र तवे इति प्रत्यय कृते सति सूतवे इति रूपं भवति तवेन इति प्रत्यय स्वर्देवेषु गन्तवे गम धातोः अत्र तवेन प्रत्यय कृते सति मकारस्य अनुसार परसवर्णे कृते सति गन्तवे इति रूपं भवति एवं क्री धातोः कर्तवे ह्री धातोः हर्तवे इति रूपं तो इत्थं व्याख्यानमत्र काशिका ग्रन्थे एतस्य सूत्रस्य सोदाहरणं वर्तते अग्रे तत्र सूत्रं यसूत्रम् अत्र भाष्ये कीदृशं व्याख्यातं वर्तते तावत् वयं विचारयामः भाष्यकारः कथयति तुमर्थे इत्युच्यते कः तुमर्थः नाम कर्ता तुमर्थः उच्यते कर्ता तुमर्थः यद्देवं नार्थः तुमर्थ ग्रहणे कर्ता अगर चेत् तुमर्थः तर्हि अत्र तुमर्थ ग्रहणस्य आवश्यकता न भवति येनैव खल्वपि हेतुना कर्तरि तुमुर्भवति तेनैव हेतुना तत्र सयादयोपि भविष्यन्ति अर्थात येनैव हेतुना तत्र कर्तरि तुमुर्भवति कर्तर्थे तुम प्रत्ययस्य विधानं भवति तेनैव हेतुना
एते से सेन असे असेन इति प्रत्यय एतेपि तत्र कर्तरि भविष्यन्ति तदर्थम् अत्र तुमर्थे से सेन असेन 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 इति रूपेण अत्र तुमर्थे इति कथनस्य का आवश्यकता वर्तते इति प्रश्नः भवति। तत्र विचारेण भाष्यकारः कथयति एवं तर्हि सिद्धे सति यत् तुमर्थ ग्रहणं करोति तद् ज्ञाप्यति आचार्यः अस्त्यन्यः कर्तुः तुमुनर्थः इति। अत्र यत् तुमर्थ ग्रहणम् अत्र कृतं वर्तते तेन भाष्यकार तेन सूत्रकारः आचार्यः ज्ञाप्यते। आचार्यः नाम पाणिनिः आचार्यः ज्ञाप्यते। किं ज्ञापयति यत् अत्र तुमर्थे इति ग्रहणं यत् वर्तते सूत्रे तुमर्थे सेन से असेन इत्यत्र यत् तुमर्थे इति ग्रहणं वर्तते तेन ज्ञायते अत्र तुमर्थः कर्तुः अन्यः वर्तते अर्थात् कर्तुः भिन्नः कश्चन अन्यः तुमर्थः वर्तते। तत्र पुनः प्रश्नः तर्हि एवं भूतः तत्र कर्तृर्थ भिन्नः तुमर्थः कः इति आशंकायाम् उच्यते। कः पुनरसौतः भावः। प्रश्नः भवति भावः कथं तुमर्थः भवति कुतो नु खल्व एतत् भावे तुमुन् भविष्यति न पुनः कर्मादिषु कारकेषु। अत्र किं वैचित्र्यं किंच प्रमाणं वर्तते। उच्यते ज्ञापकात् तावत् अयं कर्तुः अपकृष्यते। ज्ञापकात् यद अयं कर्तुः इत्यस्य अपकर्षणं विदधाति न च अस्मिन् अन्यस्मिन् अर्थे आदिश्यते। अन्यस्मिन् अर्थे तत्र आदेशः न भवति। कथम् अनिर्दिष्टाश्च प्रत्ययाः स्वार्थे भवन्ति इति नियमः। येषां प्रत्ययानां कश्चन भिन्नः पृथक्तया अर्थः न निर्दिष्टः सूत्रेण तस्य प्रत्ययस्य विधानम् अनिर्दिष्टार्थे भवति तर्हि ते प्रत्ययाः निर्दिष्टार्थाः प्रत्ययाः स्वार्थे भवन्ति इति नियमः वर्तते। तर्हि अत्र स्वार्थः कः स्वार्थे भवन्ति तद् यथा गुप्तिचकिद्भ्यः सन् यावादिभ्यः कन् एतानि सूत्राणि तत्र स्वार्थे भवन्ति। योऽसौ स्वार्थे भवन भावे भविष्यति सोऽसौ सः प्रत्ययः स्वार्थे भवन भावे भविष्यति। तो भावः एव स्वार्थः भवति। धातुः भावः एव मुख्य अर्थः भावः व्यापारः। प्रश्नः भवति किमेतस्य ज्ञापने प्रयोजनम् निर्दिष्टाः प्रत्ययाः स्वार्थे भवन्ति इत्यस्य ज्ञापनस्य प्रयोजनं किं वर्तते। उच्यते अव्ययकृतो भावे भवन्ति इत्येतत् न वक्तव्यं भवति। अर्थात अव्ययकृतः भावे भवन्ति इति यद् वाक्यं पृथक्तया निर्दिष्टं वर्तते तस्यापि आवश्यकता न भवति। अनिर्दिष्टार्थः प्रत्ययाः स्वार्थे स्वयमेव भविष्यन्ति। एवं रूपेण एतस्य व्याख्यानम् अत्र जातम्। एतस्मिन् विषये अत्र कैयटोपि किञ्चित् उक्तवान् यत् तुमर्थ ग्रहणानुवृत्त्या क्तवादीनां भावे सिद्धत्वात्। तुमर्थ ग्रहणानुवृत्त्या क्तवा इत्यादि प्रत्ययाः अपि तुमुन तत्र भावे अर्थे भवन्ति। साध्यमान रूपश्च भावः क्तवादीनां क्तवादीनां तत्र विधाने सति या कृत्वा भूत्वा इत्यादि ये प्रयोगाः वर्तन्ते ते साध्यमान रूपः वर्तन्ते। अत्र साध्यमान रूपः एव भावः भवति। स एव अत्र धात्वर्थः। घयादीनां तु धात्वर्थ व्यतिरिक्तः सिद्ध रूपः वाच्यः वर्तते। अर्थात् तत्र साध्यमान रूपः भावः घयादि प्रत्ययान्तानां तावत् सिद्ध रूपः भावः। अयं भेदः उभयोः भावयोः इत्थम् अत्र व्याख्यातवान्। अत्र नागेशभट्टः अपि कथयति भावशब्देन साध्य भावस्यैव ग्रहणमिति भावः तुमर्थ इत्यनुवादाच्च तुमोपि भावे सिद्धिः इति तत्र स्वरूपं दृष्टवान्। अग्रे तावत् अत्र सूत्रं वर्तते उदीचां मांगो व्यतिहारे इति सूत्रमस्ति। एतस्य सूत्रस्य व्याख्यानं तत्र काशिका ग्रन्थे विहितमस्ति।
यत् त्वा अत्र एवमस्ति अलम खल्लो प्रतिषेधयो प्राचाम क्त्वा इति सूत्रं वर्तते। तस्मात् क्त्वा इति प्रत्ययस्य अत्र अनुवर्तनं भवति उदीचां मांगो व्यतिहारे इति सूत्रे। तेन मांगः धातोः व्यतिहारे वर्तमानात् उदीचाम् आचार्याणां मतेन क्त्वा प्रत्ययः भवति। एवं एतस् सूत्रस्य अर्थः अपमित्य याच्यते अपमित्य हरति। अत्र अपूर्वकत्वात् अप्राप्तत्वात् विधीयते। अनेन उदीचां ग्रहणात् तु यथा प्राप्तम् भवति याचित्वा अपमयते हृत्वा अपमयते इति रूपेण भवति। अत्र अपमित्य इत्यत्र अपूर्वक मांग धातोः अत्र क्त्वा प्रत्ययः एवं रूपेण अत्र इत्वे अपमित्वा इति भवति अपूर्वकत्वात् अत्र ह्रस्वस्मित्तुक सित्तुकी कृते अपमित्य इति भवति। एवं रूपेण अपमित्य इत्यस्य उदाहरणम् इति दत्तम् अत्र क्त्वा प्रत्ययस्य। उदीचां ग्रहणात् तु यथा प्राप्तमपि भवति तेन याचित्वा अपमयते हृत्वा अपमयते इत्यपि रूपं जायते। मेंगः कृतत्वात् अस्य मेंगः कृतात्वस्य अयं निर्देशः। अर्थात् तत्र मांग धातुः नास्ति, मेंग धातुः वर्तते। अत्र आत्वं विधाय मांगः इति निर्देशात् सूत्रे वर्तते। निर्देशः कृतः ज्ञापनः नानुबन्ध कृतम् अनेजन्तत्वम् इत्यस्य अत्र ज्ञापनमपि भवति। तेन दादा घ्वदाप् इति दैपोऽपि प्रतिषेधः भवति इत्यर्थः अदाप् इत्यनेन। तो एवं एतस्य सूत्रस्य व्याख्यानं काशिका ग्रन्थे आयातम्। अधुना पश्यामः तावत् भाष्य कीदृशः विचारः वर्तते। भाष्यकारः अत्र किं विचारयति। नारायण भाष्यकारः अत्र किमर्थमेकः सानुबन्धकत्वस्य आत्मभूतस्य ग्रहणं कृते नोदीचां मेंग इत्येव उच्येत। अत्र सूत्रे मांगः इति निर्देशः यतो मेंग इति सानुबन्धः। तो मेंगः सानुबन्धकस्य आत्मभूतस्य ग्रहणं क्रियते। उदीचा मांग अत्र आत्मं कृत्वा से निर्देशः वर्तते। कथम् आत्मं कृत्वा निर्देशः। नोदीचां मेंग इति इत्येव उच्येत। तत्र उदीचां विषयेपि मेंगः इति कथनीयं स्यात्, मांगः इति कथनं कथं वर्तते। तत्र अयमप्यर्थः उदीचां मेंगः इति व्यतिहार ग्रहणं न कर्तव्यं भवति। तत्र उदीच्यां मेंगः इति व्यतिहार ग्रहणम् अत्र व्यतिहार ग्रहणं तत्र न कर्तव्यं भवति। किं कारणं तद् विषयः हि शः वर्तते। तो तद् विषयः एव अर्थात् व्यतिहार विषयः एव सः भवति इति कृत्वा तस्य पृथक्तया निर्देशः न करणीयः। व्यतिहार विषये एव हि भवति व्यतिहार विषये एव मयति। अर्थात् मेंग इति प्रत्ययः मेंग इति धातुः व्यतिहार विषये वर्तते। अतः पृथक्तया तद् न करणीयं कर्तव्यं। किं करणीयं तद्विषयो हि सः। एवं हि तर्हि सिद्धे सति यन् मेंगः सानुबन्धकस्य आत्मभूतस्य ग्रहणं करोति तद् ज्ञापयति आचार्यः नानुबन्धकृतम् अनेजन्तत्वं भवति। अर्थात् अत्र अनेजन्तत्वम् अनुबन्धकृतं न भवति। अर्थात् एजन्तत्वम् अनुबन्धकृतं भवति इति मत्वा एतादृशः प्रश्नः। अन्यथा तत्र ङकारस्य सत्त्वात् एजन्तत्वाभावात् अत्र आत्मं कथं स्यात्। तद् यत् आत्मम् अत्र निर्दिष्टं तेन कृत्ये उच्यते। तत्र ङकारः यः अनुबन्धः सः तत्र एजन्तत्वे बाधकं न भवति। नानुबन्धकृतम् एजन्तत्वम् इति नियमस्य सत्त्वात्। इत्थं व्याख्यातवान् अग्रे किमेतस्य ज्ञापने प्रयोजनम् इत्यपि प्रश्नः भवति। एतद् यद् ज्ञापनं जातं तस्य मुख्यं प्रयोजनं किं वर्तते। तदा उच्यते तत्र असरूपसर्वादेशा देशदाप्रतिषेधे पृथक्त्व निर्देशा नकारान्तत्व
असरूपत्वात् इत्युक्तं तन्न वक्तव्यं भवति। तत्र असरूप सर्वादेशदाप प्रतिषेधे। तत् असरूप सर्वादेश तत्र सर्वादेश दाप प्रतिषेधे। अदाप इति प्रतिषेध दादा गोदाप इत्यत्र यह आप इति प्रतिषेध वर्तते। तो तत्र असरूप सर्वादेश दाप प्रतिषेधे पृथक्त्व निर्देशः अनाकारन्तत्वात् इत्युक्तं तन्न वक्तव्यं तस्य आवश्यकता न वर्तते इति प्रश्नः जातः। किमर्थं पुनरिदमुच्यते न समानकर्तृकयोः पूर्वकाले इत्येव सिद्धं तत्रुच्यते अपूर्वकालार्थः। अपूर्वकालार्थः अयम् आरम्भः। पूर्वश्चासौ पूर्वं ह्यसौ याचते पश्चात् अपमयते। तो एवं रूपेण विधानाय एतस्य आवश्यकता वर्तते। इत्थम् अत्र विचारः उदीचामागो व्यतिहारे इति सूत्रे समजनि। अग्रे तावत् सूत्रं वर्तते समानकर्तृकयोः पूर्वकाले। एतस्य सूत्रस्य तावत् व्याख्यानं किमस्ति काशिका ग्रन्थे वयं पश्यामः। अत्र काशिकाकारः पूर्वं समानकर्तृकयोः एतस्य व्याख्यानं विदधाति। समानकर्तृकयोः इत्युक्ते अनेन किं ग्रहणीयं? समानः कर्तः ययोः धात्वर्थयोः। ययोः धात्वर्थयोः अर्थात् एवं भूतः कश्चन वाक्यविशेषः यत्र धातुद्वयस्य प्रयोगः वर्तते उभयोः धात्वोः एकः एव कर्ता भवतु। समानः कर्ता ययोः धात्वर्थयोः तत्र पूर्वकाले धात्वर्थे वर्तमानात् धातोः त्वा प्रत्ययः भवति। अत्र समानः कर्तृकयोः धात्वर्थः एकः धात्वर्थः पूर्वकालः स्यात् एकः धात्वर्थः अपरकालः स्यात्। समानः कर्ता ययोः धात्वर्थे तत्र पूर्वकाले धात्वर्थे वर्तमानात् यः धातुः तस्मात् धातोः क्ता प्रत्ययो भवति। शक्तिमतोर्भेदस्य अविवक्षितत्वात् समानकर्तृकता। शक्तिमतोः भेदस्य तत्र अविवक्षा भवति, तत्र विवक्षा न भवति। इति कृत्वा तत्र समानकर्तृकत्वं यथा भुक्त्वा व्रजति इति प्रयोगं वर्तते। अत्र भुजधातुः व्रजधातुः। भुजधातुः इति भक्षणार्थे वर्तते, व्रजधातुः अत्र गत्यर्थे वर्तते। उभयोः कर्तः कश्चन देवदत्तादिः। तो देवदत्तः भुक्त्वा ग्रामं व्रजति इति प्रयोगः तत्र वक्तुं शक्यते। एतस्मिन् विषये किमस्ति? समानकर्तृकत्वं वर्तते। पूर्वकाले वर्तमानः धातुः भवति भुजधातुः। तस्मात् अनेन सूत्रेण क्त्वा प्रत्यये कृते सति भुक्त्वा व्रजति इति रूपं जायते। एवं पीत्वा व्रजति। द्विवचनम् अतन्त्रम्। अत्र द्विवचनं सूत्रं समानकर्तृकयोः इत्यर्थे द्विवचनं वर्तते। तर्हि द्विवचनं किमर्थं? तत्र द्विवचनम् अतन्त्रं वर्तते अर्थात् अविवक्षितम् अस्ति। स्नात्वा पीत्वा भुक्त्वा दत्त्वा व्रजति इत्यपि वक्तुं शक्यते। अत्र समानकर्तृकयोः केवलं द्वौ एव धात्वर्थौ तत्र भवतः। अत्र अनेकेपि धातवः भवितुम् अर्हन्ति। यथा स्नात्वा पीत्वा भुक्त्वा दत्त्वा व्रजति। अत्र व्रजति पूर्व तत्र अपरकालिका क्रिया, किन्तु स्नात्वा पीत्वा भुक्त्वा दत्त्वा इति तत्र व्रज धात्वर्थ पूर्वकाले स्थिताः एते धात्वर्थाः सन्ति। तेषु धातुषु पूर्वकालेषु स्थितेषु विद्यमानात् षणा धातोः पा धातोः भुज धातोः दा धातोः तत्र क्त्वा प्रत्यये कृते सति स्नात्वा पीत्वा भुक्त्वा दत्त्वा व्रजति इति प्रयोगतः समानकर्तृकौ हि केवलं द्वयोः एव धात्वर्थयोः स्थितिर्भवेन्नाम एवं नास्ति। समानकर्तयोरिति किं? भुक्तवति ब्राह्मणे गच्छति देवदत्तः। अत्र भुक्तवति ब्राह्मणे गच्छति देवदत्तः इत्यत्र किमस्ति? अत्र समानकर्तृकत्वं नास्ति। भुजधातोः अत्र कर्ता कश्चन यज्ञदत्तादिः। गमनक्रियायाः कर्ता भवति देवदत्तः। तो ब्राह्मण भुक्तवति ब्राह्मणे अत्र ब्राह्मणः भुजधातोः कर्ता भवति। देवदत्तः अत्र गमधातोः कर्ता भवति। अत्र भिन्नकर्तृकयोः स्थितिः वर्तते, समानकर्तृकयोः स्थितिः नास्ति। अतः अत्र क्त्वा प्रत्ययः भुजधातोः न भवति। पूर्वकाले इति किं? व्रजति च जल्पति च।
अर्थात पूर्वं व्रजति पश्चात् जल्पति। अत्र पूर्वकाले व्रज धातुर्नास्ति, अतः अत्रापि न भवति। आस्यं व्यादाय स्वपिति चक्षुः समीक्ष हसतीत्युपसंख्यानं पूर्वकालत्वात्। आस्यं व्यादाय स्वपिति चक्षुः समीक्ष हसति इत्युपसंख्यानं पूर्वकालत्वात् एतस्यापि प्रयोगस्य उपसंख्यानं करणीयं स्वीकरणीयं वा। अत्र व्यादाय स्वपिति, यत्र व्यादानं स्वपनक्रिया उभय क्रियाद्वयमपि भवति। एवं चक्षुः समीक्षः हसति, समूह चक्षुः समीक्षणं एवं तत् चक्षुः सम्मील्य, तो चक्षुषा सम्मीलनं, चक्षुः सम्मीलनं हसनम् इति अत्र उभय तत्र क्रियाद्वयमपि एक कालावच्छेदेन भवति इति ज्ञायते। किन्तु अत्र पूर्वकालत्वमपि भवति तस्य, यतोहि पूर्वं मुखव्यादानम् अनन्तरं स्वपनम्, एवं पूर्वं चक्षुः सम्मीलनम् अनन्तरं हसनम्, एवं कृत्वा अत्र पूर्वकालमादाय व्यादाय इति क्त्वा सति ल्यपि सति व्यादाय इति भवति, एवं सम्मिल्यत्यपि भवति। इत्थम् एतस्य सूत्रस्य व्याख्यानं काशिका ग्रन्थे सञ्जातं। वयं विचारयामः अत्र भाष्यदृष्ट्या एतस्य सूत्रस्य विषये। भाष्ये अत्र भूयान् विचारः वर्तते, यथा कालम् अत्र एतस्य व्याख्यानं तत्र वयं कुर्मः। अत्र प्रश्नः भवति, इह कस्मात् न भवति पूर्वं भुङ्क्ते पश्चात् व्रजति इति। पूर्वं भुङ्क्ते पश्चात् व्रजति इति वाक्यं वर्तते। अत्र पूर्वकाले भोजनक्रिया, पश्चात् काले भोजनक्रिया, उभयोः कर्तृ समानकर्तृकत्वं वर्तते। अतः अत्र समानकर्तृकत्वेपि पूर्वकालेपि अत्र पूर्वं भुङ्क्ते पश्चात् व्रजति इत्यत्र क्त्वा प्रत्ययः भुजधातोः कथं न भवति इति प्रश्नः। स्वशब्देन उक्तत्वात् न भवति। अत्र स्वशब्देन उक्तत्वात्, अत्र स्वशब्देन अर्थात् अपरवाची यः शब्दः भवति, अपर पश्चात् गच्छति। पूर्वकाले अत्र पूर्वं भुङ्क्ते, अत्र पूर्वशब्दोऽपि अत्र प्रयुक्तः वर्तते पूर्वकाले इत्युक्ते सति। पश्चात् भावनी या क्रिया तस्य पश्चात् इस शब्देन कथनं वर्तते, तो स्वशब्देन उक्त्वा अत्र न भवति। न तर्हि इदानीं भवति पूर्वं भुक्ता ततो व्रजति, अत्रापि तथैव न भवति। नैतत् क्रिया पौर्वकाल्यम्, अत्र क्रियायाः पौर्वकाल्यमपि न वर्तते। किं तर्हि कर्तृपौर्वकाल्यमेतत्, कर्तुः पौर्वकाल्यं वर्तते। पूर्वं भुक्त्वा पूर्वं भुक्त्वा एवं अत्र काल्यम् एतत्, अत्र कर्तृपौर्वकाल्यं वर्तते। पूर्वं ह्यसौ भुक्त्वा अन्येभ्यः भोक्तृभ्यः ततः पश्चात् व्रजति अन्येभ्यो व्रजितृभ्यः इति एकं वाक्यं। पूर्वं ह्यसौ भुक्त्वा अन्येभ्यः भोक्तृभ्यः ततः पश्चात् अन्येभ्यः भोक्तृभ्यः ततः पश्चात् व्रजति अन्येभ्यो व्रजित। तो पूर्वं ह्यसौ भुक्त्वा अन्येभ्यः भोक्तृभ्यः, तो अन्येभ्यः भोक्तृभ्यः पूर्वं भुक्त्वा पश्चात् व्रजन्तेभ्यः पश्चात् व्रजति अन्येभ्यः व्रजृतेभ्यः। अत्रापि पौर्वकाल कथं न भवति, एकस्मान् न भवति। एवं रूपेण अत्र अग्रे तत्र भवति विचारः, एकस्मान् न भवति आस्यते भोक्तुम् आस्यते। अत्र कथं न भवति, कुतः कस्मान् न भवति, किम आसे आहो स्युत् भुजे। अत्र आह धातोर्भवो नाम अथवा भुज धातोः भवेत् नाम किं स्यात्, अत्र आस्यते भुङ्क्तुमिति कुत्र स्यात्। अत्र प्रश्नः भवति भुजे कस्मान् न भवति, तस्य उत्तरं ददाति अपूर्वकालत्वात्। अत्र पूर्वकालत्वं नास्ति इति कृत्वा न भवति। आसेस्तर्हि कस्मान् न भवति, यस्मात् अत्र लट् भवति, लट् लकारः भवति तत् न भवति। एतदत्र ग्रहणं प्रष्टव्यं लडत्र कथं भवति।
अत्र लटः विधानं पूर्वं कथं भवति उच्यते लट् छात्र वासरूपेण भविष्यति। तो लट्कार वासरूपिणा अत्र भवति। तो एवं अग्रेपि एतस्य सूत्रस्य विचारः वर्तते। समयाभावात् अद्य सर्वं नोच्यते। श्वः एतस्मिन् विषये अपरोऽपि विचारः भविष्यति। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।